हरिः ओम इदगुं हविः प्रजननं मे अस्तु दशवीरगुं सर्वगणगुं स्वस्मै आत्मशनि प्रजाशनि पशुशनि रोगशनि अभयशनि अग्नेः प्रजा बहुलां मे करोत्पन्नं भयो एतो अस्मां सुधत्ता शिवगुंरजः पितुरत्रायुधामभिः दिवासरागुंसि बृहति विविक्षस आत्मेकं वर्तते तमः अग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु पुष्पाणि गृहीत्वा पुष्पाञ्जलिः